उद्बुध्यस्वाग्ने प्रतिजागृष्येनमिष्टा पूर्ते सगं सुजेता मयं च पुनः कृण्वग्स्त्वा पितरं युवानमन्वा त्वागंसि त्वयि तन्तु मेतम् इदं विष्णुर्विचक्रमे त्रेदानि ददे पदं समूढमस्य पागं सुरे विष्णोरराटमसि विष्णो पृष्टमसि विष्णो स्नप्त्रेस्तो विष्णोस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वाम् ॐ अधिदेवता प्रत्यधिदेवता संहिताय बुधाय नमः ॐ अष्टौ देवा वसवः सोम्यासः चतुस्रो देवी रजराश्रविष्टाः ते यज्ञं पान्तु रजसः परस्तात् संवत्सरेणमृतगस्वस्ति यज्ञन्नः पान्तु वसवः पुरस्तात् दक्षिणतोऽभियन्तु श्रविष्टाः पुण्यन्नक्षत्रमभिसंविशाम मानो अरातिरघसगं सागन् ॐ धनिष्ठा नक्षत्रदेवता वसुभ्यो नमः ॐ आनो भद्राः क्रतवो यन्तु विश्वताः।